दक्षिणो हस्तो दक्षते उत्साहकर्मणः दिक् हस्त प्रकृतिः एतावत्पर्यन्तमासीत्। दक्षिणो हस्तो दक्षते उत्साहकर्मणः दक्षिणहस्तः दक्षिणः हस्तः इत्यस्ति खलु, सः कस्मात् धातोरागतः इति चेत् उत्साहार्थकस्य दक्षधातोः आगतः। उत्साहार्थकात् दक्षधातोरागतः। उत्साहकर्मणः न उत्साहार्थकस्य न उत्साहार्थकात्। दाशतेर्वा स्यात् दानकर्मणः अथवा दानकर्मार्थकः यः दाश्रधातुः दाश्रदाने इति धातुः तस्मात् धातुतः वा आगतः वा तो हस्तेन दीयते दाश्रधातुतः आगतः हस्तशब्दः। बहु वक्तव्यं विवरणीयं किमपि नास्ति। अथवा अन्यं निर्वचनं प्रदर्शयति हस्तो हन्ते प्राशुरहनन्। हस्तः इति शब्दः हन हिंसागत्योः इत्यर्थः खलु, तस्मात् धातुतः आगतः इति वा वक्तुं शक्यम्। हस्तो हन्ते किमर्थं प्राशुरहनन् हननं कर्तुम् अयं प्राशु नाम वेगवान् वेगी स्पीड् अस्ति। यत्किञ्चित् आगच्छति चेत् हस्त एव अग्रे गच्छति खलु, एवं ठप् इति हस्त एव चलति। प्राशुरहनने यत्किञ्चित् प्रहारं कर्तुं पादः न गच्छति हस्तः गच्छति। हस्तः यदि न गच्छति तर्हि पादः गच्छति। अस्माकं हस्तेन कर्तुं न शक्यते चेत् पादेन कदाचित् प्रयासः क्रियते, किन्तु हस्तः एव वेगवान्। किमपि देहे भवति चेत् हस्त एव गच्छति खलु। तत्र प्रहारं कर्तुं हस्त एव कण्डूतिर्भवतु मशकस्य दंशनं भवतु हस्त एव गच्छति। मुखे किमपि जातम् एवं गच्छति, शिरसि किमपि जातम् एवं हस्त एव तत्र वेगेन गच्छति। प्राशुः वेगवान्। तस्मात् हस्तशब्दः हन इति हिंसार्थकधातोरागतः इति वा वक्तुं शक्यम्। देहि स्तोतृभ्यः कामान् शिक्षा इत्यस्ति। शिक्षा स्तोतृभ्यः। शिक्षा नाम देहि इत्यर्थः। देहि स्तोतृभ्यः कामान्। कामाः नाम विषयाः अभीष्टाः विषयाः तान् देहि। मा अस्मान् अतिदम्हि अस्मान् त्यक्त्वा विहाय अतिहाय मा ददातु। अस्मान् त्यक्त्वा अन्येभ्यः मा ददातु। अन्येभ्यः नैव ददातु इति न उच्यते। अस्मान् त्यक्त्वा न ददातु, अस्मानपि अन्तर्भावे ददातु। अन्येभ्यः न देयम् इति न अर्थः। अन्येभ्यः कदापि न देयम् तर्हि अन्येपि जीवेयुः खलु। अन्येभ्यः दीयते किन्तु अस्मान् त्यक्त्वा न ददातु। मा अस्मान् अतिहाय दाः मा अतिदम्हि इत्यस्य अर्थं विवृतवान्। मा अस्मान् अतिहाय दाः अस्मान् अतिक्रम्य मा ददातु। किम् इति चेत् भगः धनम् ऐश्वर्यम् नः अस्तु। भगः नः अस्तु। भगो नः इति मन्त्रे अस्ति ऐश्वर्यम् अस्माकं भवतु। कर्मकाण्डीय मन्त्रेषु विषयाणां प्रार्थना एव मुख्यतया भवति।
कर्मकाण्डमन्त्रेषु। ज्ञानकाण्डमन्त्रेषु ज्ञानप्रधानं भवति। तत्र तु विषयप्रधानता एव दृश्यते। बृहद्वदेम स्वे वेदने, स्वे वेदने बृहद्वदेम, स्वे वेदने नाम स्वगृहे इत्यर्थः। वेदनं नाम गृहम्, वेदनं नाम गृहम्। स्वे वेदने विन्दन्ति अत्र सुखं, यत्र सुखं विन्दन्ति यस्मिन् स्थाने स्थानं वेदनम् इति निर्वचनं प्रदर्श्यते। विन्दन्ति नाम प्राप्नुवन्ति, लभन्ते। विन्द लाभे इति धातुरस्ति खलु, विन्दन्ति। तर्हि वयं बृहत् वदेम नाम युष्माकं यत् महत्त्वमस्ति तत् महद्वाक्यं वदेम, अर्थात् स्तुत्यात्मकं महिमवर्णनात्मकं वचनं कथयामः। कुत्र? अस्माकं गृहेषु। तद् गृहेषु सर्वदा पूजा स्तुत्यादिकं कुर्मः इत्यर्थः। भगशब्दः ऐश्वर्यार्थकः कस्मात् धातोरागतः इति चेत् वदति भगो भजते। भज सेवायाम् इति धातुरस्ति खलु, तस्मात् धातुतः भगशब्दः आगतः इति वक्तुं शक्यते। भज्यते सेव्यते, ऐश्वर्यं सेव्यते, भज्यते सेव्यते इति भगः उच्यते। तर्हि बृहत् वदेम इत्यत्र बृहत् इत्यस्ति, बृहत् इति महतो नामधेयम्। बृहत् इति यदस्ति तत् महतः शब्दः, महतः नामधेयम्। महत् इति यदस्ति तस्य पर्यायः इत्यर्थः। महत् पर्यायः बृहत् शब्दः। परिवृढं भवति, यत् महदस्ति तत् परिवृढं भवति। परिवृढं नाम महत्, बृहत्। ब्रह्मा परिवृढः इति उच्यते खलु, मुण्डकोपनिषदः प्रथममन्त्रे एव अस्ति। ब्रह्मा परिवृढः श्रुततः इति भाष्यकारः लिखति। ब्रह्मा नाम महान् इत्यर्थः। परिवृढशब्दस्य महान्, परिवृढः महान्, व्यापकः, विभुः। बृहत् शब्दः महत् पदपर्यायः। तत् स्पष्टीकर्तुं परिवृढं भवति, महत् भवति। वीरवन्तः इत्यस्ति। वीरवन्तः नाम वीरयुक्ताः, वीरयुक्ताः नाम कल्याणवीराः वा। वीरवन्तः नाम वीरयुक्ताः अथवा कल्याणवीराः। वीरशब्दस्य कः अर्थः? कल्याणवीराः नाम उत्तमकार्येषु उत्साहयुक्ताः कल्याणवीराः। उत्तमोत्तमकार्येषु अत्यन्तम् उत्साहः। यज्ञकार्यं, पूजाकार्यं, समाजसेवाकार्यम्, अन्यस्य उपकारकार्यम्, ईदृशं यत् प्रशस्तं कार्यमस्ति तत्र उत्साहयुक्ताः कल्याणवीराः। वीरवन्तः नाम कल्याणवीराः इत्यप्यर्थः। वीरा नाम केवलं फैटिंग कर्ता इत्येव न अर्थः। साधारणमर्थम् इदानीं वीरशब्दस्य साधारणमर्थं निरूपयति। साधारणार्थः कः अस्ति? वीरो वीरयत्यमित्रान् वेदेर्वा स्यात् गतिकर्मणः वीरयतेर्वा। वेतेर्वा स्यात् गतिकर्मणः वीरो वीरयत्यमित्रान्। ईरक्षेपे इति धातुरस्ति। ईरयति नाम क्षिपति इत्यर्थः। वी इत्युपसर्गः अस्ति चेत् वीरयति, वीरयति नाम क्षिपति। कान्? अमित्रान्। अमित्राः नाम शत्रवः। शत्रून् इतस्ततः विक्षिपति इति कारणात् वीरः।
शत्रवः आगच्छन्ति चेत् स्वसामर्थ्येन इतस्ततः क्षिपति। सः वीरः। अमित्रः नाम वीरः। अमित्रः वीरः न, अमित्रः नाम शत्रु। अमित्र शब्दस्य अर्थः शत्रु। तो वेदेर्वा स्यात् गतिकर्मणः वीरयतेर्वा। अथवा गत्यर्थकात् वित धातोः वीरशब्दः आगतः इति वक्तुं शक्यते। अथवा ईरक्षेपे धातुतापि वीरयतेर्वा इत्युक्तवान्। वीरयति, विविधम् ईरयति इति वीरः इति उच्यते। अर्थात् अनेकधा सः क्षिपति शत्रुः, तस्मात् वीरः। अनेकधा क्षिपति वीरः। इदानीं सीम् इति परिग्रहार्थीयः सीम् इति परिग्रहार्थीयो भाषायाम्। सीम् इति निपातः अस्ति, सः परिग्रहार्थीयः। परिग्रहः नाम ज्ञायते वा? अत्र निरुक्तशास्त्रे परिग्रहः नाम सर्वतो भावः। सर्वतो भावः परिग्रहः इत्युच्यते निरुक्तशास्त्रे। परितः ग्रहणं। परितः नाम सर्वतः खलु, अभितः परितः। सर्वतो भावार्थे सीम् इति निपातस्य प्रयोगः। अथवा सीम् इति निपातः कदाचित् पदपूरणः अपि भवति। परिग्रहार्थे पदपूरणार्थे द्विधा अस्य प्रयोगः वेदे दृश्यते। प्रसीमादित्योऽसृजत् मंत्रवाक्यम् उद्धृतवान्। प्रसीमादित्यः असृजत्। आदित्यः सूर्यरश्मीन् प्रासृजत्। आदित्यः प्रासृजत्। कथं? सीम्। सीम् नाम सर्वतः। सूर्यः किरणं विस्तारयति सर्वत्र खलु, एकमपि स्थानं त्यक्त्वा न करोति, सर्वत्रैव विस्तारयति। सीम् प्रासृजत् नाम सर्वतः, सर्वत्र एव प्रासृजत्। प्रासृजत् विस्तारितवान्, प्रसारितवान्। प्रासृजत् सर्वतः इति वा प्रासृजत् केवलं प्रासृजत् इति वा अर्थः? तथा अर्थः गृह्यते चेत् पदपूर्णार्थे अस्ति इति मन्तव्यम्। सर्वतो भावः गृह्यते चेत् सर्वतो भावार्थे निपातः अस्ति इति मन्तव्यम्। उभयथापि प्रदर्शितम्। उभयथापि अत्र सम्भवः अस्ति इत्यर्थः। केवलं प्रसारितवान् इत्येव अर्थः, सर्वतः इति भावः नास्ति। तदापि सीम् इति तु पदपूर्णार्थे भवति। एवं नास्ति सर्वत्र एव प्रसारितवान् इत्यर्थः आवश्यकः चेत् सर्वत्र प्रासृजत्, सर्वतो भावार्थे सीम् प्रासृजत्, सर्वतः प्रासृजत्। वेदे किं भवति? उपसर्गः क्रियापदेन सह एव तिष्ठति इति वक्तुं न शक्यते। उपसर्गः यत्र कुत्रचित् तिष्ठति। अत्र पश्यतु, प्र इति आरम्भे
प्रसीमादित्यो असृजत् असृजत् इति क्रियापदम् अन्ते अस्ति प्र इति निपातः प्रथममेव अस्ति अन्यत् दर्शयति विसीमतः सुरुचो वेन आवः ब्रह्मसूक्तस्य मन्त्रः ब्रह्मज्ञानं प्रथमं पुरस्तात् विसीमतः सुरुचो वेन आवः इति मन्त्रः आगच्छति तर्हि हिरण्यगर्भः यः अस्ति सः आदित्यत्वेनापि वर्ण्यते यः सूर्यमस्ति सूर्यमण्डलं तत् हिरण्यगर्भरूपेण उच्यते वेदेषु एवं प्रयोगः अस्ति विसीमतः सुरुचो वेन आवः तर्हि वि आवः व्यावः इनः नाम सूर्यः इनः नाम सूर्यः सः सीं व्यावः किं सुरुचः रश्मि आदित्य रश्मिं सीं सर्वत्र सः प्रसारितवान् व्यावः व्यावृणोत् सर्वतो भावार्थे प्रयोगः इत्यर्थः व्यावृणोत् सर्वतः आदित्यः सर्वतो भावार्थे सुरुचः काः आदित्यरश्मयः किमर्थं सुरुचः इत्युच्यन्ते सुरोचनात् सुरोचनात् रुचदीप्तौ इति धातुरस्ति खलु रुचदीप्तौ तर्हि सम्यक् दीप्तिरस्ति इति कारणात् सुरुचः इत्युच्यते सुरुक् सुरुचौ सुरुचः सम्यक् दीप्तिः यासामस्ति ताः सुरुचः अथवा अपि वा सीमा इत्येतत् अनर्थकम् उपबन्धम् आददीत पञ्चमी कर्माणम् अथवा सीमा इति सीमतः इत्यस्ति खलु विसीमतः प्रथमं पदच्छेदः कृतः सीम अतः सीमतः सीम् इति निपातः प्रदर्श्यमानः अस्ति सीम अतः सीमतः इति आगतः इदानीं दर्शयति एवमपि शक्यते सीम सीमा इति उपबन्धः उपबन्धः नाम प्रत्ययः निरुक्तशास्त्रे उपबन्धशब्दस्य अर्थः प्रत्ययः तर्हि सीमतः इति पञ्चम्यर्थक उपबन्धः इत्यर्थः पञ्चम्यर्थक उपबन्धः पञ्चमी कर्माणम् उपबन्धम् आददीत आददीत नाम गृह्णीयात् पञ्चम्यर्थक प्रत्ययः अयं सीमतः सीमतः पञ्चम्यर्थक प्रत्ययः
प्रत्यय हिन्दीग्रन्थे तथैव मूलव्याख्याग्रन्थेपि तथैव अस्ति प्रत्ययः पंचमीकर्माणं नाम पंचम्यर्थकम् पंचम्यर्थकम् उपबन्धम् आददीत तर्हि सीम्नः सीमतः सीमातः मर्यादातः सीमा मर्यादा इदानीं सीमा इत्यदस्ति खलु तत् साम्येन अन्यान् शब्दानपि स्मरति सीमन् इति शब्दः सीमा इति शब्दः सीमा सीमानौ सीमानः इति शब्दः अस्ति सीमा बौण्डरी इत्यर्थेव सीमा सीमे सीमाः इति आकारान्तस्त्रीलिङ्गशब्दः अपि तस्मिन्नेव अर्थे भवति तत्र अर्थभेदः नास्ति तस्मिन्नेव अर्थे सीमा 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 सीमे सीमाः सीमा सीमानौ सीमानः पुल्लिङ्गे तत् किं भवति सीमशब्दस्य सीमन् शब्दस्य तसिल् प्रत्यय क्रियते चेत् किं भवति पञ्चम्यास् तसिल् क्रियते सीमतः इति अपदान्तस्य न लोपः तः इति तसिल् प्रत्ययस्य रूपम् सीमतः तस्मात् स्मरति पूर्वदिक्तः सूर्यः व्यावृणोत् पूर्वसीमातः व्यावृणोत् एवं सीमार्थः अपि अत्र गम्यते तर्हि सीम्नः सीमन् शब्दस्य पञ्चम्यां सीम्नः सीमतः इति सीमन् शब्दस्य पञ्चम्यास् तसिल् क्रियते चेत् सीमतः तस्य अर्थं स्फुटीकर्तुं सीमातः तथापि सम्यक् न जातमिति मर्यादातः स्पष्टीकरणोपरि पुनः स्पष्टीकरणं सीमातः आदन्तः तसिल् सीमा सीमातः पंचम मर्यादातः सीमानां मर्यादा इदानीं तर्हि सीमा शब्दस्य निरुक्तिः कथं भवितुमर्हति इति चेत् सीमा मर्यादा विशीव्यति देशौ इति धातु का अस्ति सीव्यति शिच न शिंग बंधने बंधने इति धातु तर्हि सीव्यति नाम स्टिचिंग करोति इत्यर्थः स्टिच करोति सीव्यति वस्त्रं सीव्यति स्यूतं सीव्यति विशीव्यति नाम कः अर्थः विभेदयति विच्छेदयति उद्बध्नाति बंधनम उद्बन्धन विरुद्धार्थ तर्हि सीमा किं करोति देशौ विशीव्यति देशद्वयं विभिन्नं करोति एवमस्ति चेत् अत्र भारतदेशः अत्र नेपालदेशः सीमा किं करोति देशद्वयं विभजते विशीव्यति नाम विभजते तर्हि सीमा इति किमर्थम् उच्यते विशीव्यति देशौ तस्मात् सीमा निर्वचनमेतत् सीमा शब्दस्य निर्वचनं विशीव्यति देशौ केवलं चीना देशः भारतदेशः नेपाल देशः इति राष्ट्रस्तरे एव स्यादिति नास्ति साधारणतया अस्माकं स्तरे अपि भवितुमर्हति
अस्माकमत्र सीमा अस्ति, सीमातः परं गवर्मेण्ट् स्थानम् आरब्धं, तर्हि सीमा किं करोति? गवर्मेण्ट् स्थलम् अस्माकं प्रैवेट् स्थलम् इति स्थलद्वयं विभजते। विषयव्यतिदेशौ। निरुक्तशास्त्रं मन्दं मन्दं पठ्यते चेत् बहु सम्यक् अस्ति। मन्दं मन्दं तत्र सावधानं पठेत्। शीघ्रं गच्छामश्चेत् न भवति। एवं वर्गाणां परिमितिः अस्ति, एवमस्ति चेत् न भवति। मन्दं मन्दं चलति चेत् सम्यक् अस्ति। विषयव्यतिदेशौ इति। इदानीं त्व इत्यस्य प्रयोगं दर्शयति। त्व इति विनिग्रहार्थीयं सर्वनाम अनुदात्तम् अर्धनाम इति। त्व इति निपातः, तत् विनिग्रहार्थीयं सर्वनाम अनुदात्तं, तत् निपातानां मध्ये सर्वनाम इदानीम् उद्धरति। त्व इति सर्वनाम अनुदात्तप्रकृतिकमस्ति इति वदति। तत् विनिग्रहार्थीयमस्ति। विनिग्रहार्थः इति पूर्वमागता आसीत्। विनिग्रहार्थीयं त्व इति सर्वनाम, तत् अर्धनाम इत्येके। अर्धनाम नाम हाफ पर्याय। अर्धनाम इत्येके। केचिदाचार्याः तत् अर्थपर्यायशब्दः इति वदन्ति। एतत् सर्वनाम नास्ति इति प्रदर्शयितुम् इदानीं ग्रन्थकारः उद्युक्तः अस्ति। तत्र त्व इति यदस्ति तत् सर्वनामनां तालिकायां पठितं कैश्चित् निरुक्ताचार्यैः। सर्वनाम एव तत् न भवति, न तत् निपात एव न भवति, सर्वनाम भवति इति प्रदर्शनार्थम् उद्धृतवान् अस्ति। तत् नेक्स्ट् तस्य विवरणेन ज्ञायते। इदानीं न उक्तवान्। कैश्चित् त्व इति शब्दः निपात इति गृहीतः, नायं निपातः, इदं सर्वनाम यथा इति मन्त्रः देयः आसीत्। तथा न प्रदत्तवान्, किन्तु अग्रिमविवरणेन अस्माभिः ज्ञातुं शक्यते, एवं प्रदर्शयितुम् उद्धृतवान् अस्ति। न इमे अर्धः तद्भिन्नं। तत्र सामि इत्यपि अस्ति अर्धः। सामीकृतं। इदानीं दर्शयति। पश्यतु, सर्वनाम एव अस्ति। ऋचान् त्वः पोषमास्ते पुपुष्वान् गायत्रन्त्वो गायति शक्वरीषु ब्रह्मात्वो वदति जातविद्यां यज्ञस्य मात्रामुविमिमीत उक्त्वः। ऋचां त्वः पोषमास्ते पुपुष्वान्। अत्र कथे इति ऋत्विक्कर्मणां विनियोगमाचष्टे। ऋत्विक्कर्मणां विनियोगम् आचष्टे वदति। ऋत्विजः ये सन्ति तेषां विनियोगः। यज्ञे चत्वारः ऋत्विजः भवन्ति इति युष्माभिः ज्ञायते। होता, उद्गाता, अध्वर्युः, ब्रह्मा इति चत्वारः ऋत्विजः। तत्सहायकाः अन्येपि स्युः, किन्तु प्रधानतया चत्वारः एव ऋत्विजः। इदानीं यज्ञकर्मणि तेषां किं किं कार्यम् इति वर्णयति अस्मिन् मन्त्रे।
ऋचां त्वः पोषमास्ते पुपुष्वान्। त्वः नाम कश्चित्, त्वः कश्चित् पुपुष्वान्, पुपुष्वान् नाम पोषणकर्ता, वृद्धिकर्ता इत्यर्थः। सः ऋचां पोषम आस्ते, ऋचां वृद्धिं करोति, अर्थात ऋचाम् उच्चारणं करोति। ऋचाम् उच्चारणं कः करोति ऋत्विक्षु? होता ऋचाम् उच्चारणं करोति, तर्हि सः ऋङ्मन्त्राणाम् उच्चारेण यज्ञस्य वृद्धिं साधयति इत्यर्थः। पुपुष्वान् नाम पोषकः वर्धकः। सः स्वकार्यं निर्वहन् यज्ञं वर्धयति। गायत्रं तु गायति शक्वरीषु, शक्वरीषु त्वः, शक्वरीषु गायत्रं गायति, त्वः कश्चित् शक्वरीषु गायत्रं गायति। तर्हि गायत्री इति छन्दः अस्ति, गायत्री इति छन्दः। सः गायत्री छन्दः, गायत्री छन्दोबद्धं मन्त्रं सः शक्वरी छन्दस्सु गायति। ऋत्विक्षु गायकः कः? उद्गाता, उद्गाता गायकः। तर्हि गायकः नाम सः सामवेदीयः। सामवेदे किं भवति? ऋङ्मन्त्राणामेव सामवेदीयस्वरानुसारेण गानं भवति। तदा किं भवति? छन्दसः परिवर्तनं भवति। तत्र यथा सङ्गीतशास्त्रे भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते, एकं छन्दः, न एकः तालः। भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते। तालः भिन्नः खलु। तर्हि उच्चारशैली भिन्ना भवति चेत् तालः भिन्नो जातः। पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम्, इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे। पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम्, इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे। अत्र सन्ति खलु तालज्ञाः एव सन्ति, तबलाज्ञाः। एक एव श्लोकः भिन्नरीत्या भवति। एवमेव गायत्रं तु त्वः कश्चित् गायत्रं शक्वरीषु गायति। शक्वरी इति छन्दः वेदे। शक्वरी लौकिकछन्दस्सु शक्वरी इत्यस्ति। त्रयोदशवर्णात्मकछन्दः शक्वरी इत्युच्यते। त्रिष्टुप् जगति पंक्ति त्रिष्टुप् जगति चैव तथाति जगति मता शक्वरी। त्रयोदशवर्णात्मकछन्दः शक्वरी इत्युच्यते। त्वः ब्रह्म, कश्चित् जनः तत्र ब्रह्म, सः जातविद्यां वदति। जातविद्यां नाम प्रसंगे जाते जाते विद्यां वदति इति लिखति। जाते जाते विद्यां वदति नाम प्रसंगे प्राप्ते प्राप्ते सति तत्र बोधं जनयति। ब्रह्मणः यज्ञे किं कार्यं? ऋत्विजां कार्यं पश्यन् सः ब्रह्म यज्ञं चालयेत्। इदानीम् एवं जातम्, अंपैर् यथा भवति क्रीडायां तद्वत् भवति।
अंपैर् कार्यं करोति ब्रह्म। तूष्णीं तिष्ठति, सः किमपि न करोति, यज्ञकार्यं किमपि न करोति। तूष्णीं स्थित्वा त्वया एवं कर्तव्यम्, इदानीम् आहुतिं स्थापयतु, शीघ्रं शीघ्रं शीघ्रं, भवता तु न स्थापितः, शीघ्रम्। अंपैर् अपि तथा खलु क्रिकेट् क्रीडायां क्रीडकः नास्ति, सः क्रीडाचालकः। एवं ब्रह्म, ब्रह्मा नाम सर्वविधप्रक्रियां जानीयात्। अस्मिन् काले ब्रह्माणः विरलाः, तस्मात् यागकर्मणि किं कुर्वन्ति, यं कञ्चित् मन्दबुद्धिं जनं ब्रह्मणि प्रवदति, ब्रह्मस्थाने स्थापयति, स तूष्णीं तिष्ठति। मया दृष्टः अस्ति। अध्वर्युः यः सम्यक् कुशलः अस्ति, तम् अध्वर्युं कुर्वन्ति। अध्वर्युः एकः सम्यक् अस्ति, सर्वं सम्यक् चलति, ब्रह्मा न आवश्यकः। किन्तु शास्त्रानुसारं ब्रह्मा तु आवश्यकः, तर्हि किं कुर्मः? यज्ञं यः चालयितुं न पारयति, सः ब्रह्मणः स्थाने तिष्ठति। तर्हि चालकः आवश्यकः खलु, अध्वर्युः, सः दक्षः तिष्ठति। पूर्वकाले दक्षः ब्रह्मापि तिष्ठति। ब्रह्मा किं विधीयः इति ज्ञायते वा? अथर्ववेदीयः ब्रह्म। ईदृशप्रश्नाः नेट् परीक्षायां भवन्ति। ब्रह्मा अथर्ववेदीयः, चतुर्वेदविदज्ञः अस्ति, किन्तु तस्य अथर्ववेदित्वमेव विशिष्टम्। यज्ञस्य मात्रां विमिमीत उक्त्वा, यज्ञस्य मात्रा नाम यज्ञस्य प्रक्रियाः इत्यर्थः। मात्रा मीयते अनया इति मात्रा, मात्रा मीयते निर्मीयते, मीयते अनया इति मात्रा यज्ञप्रक्रिया। यज्ञप्रक्रियाभिः यज्ञः निर्मितो भवति खलु, तर्हि मात्रा नाम यज्ञप्रक्रिया इत्यर्थः। यज्ञस्य प्रक्रियां विमिमीते प्रचालयति त्वः कश्चित् अध्वर्युः इत्यर्थः। यज्ञस्य प्रक्रियां चालयति अध्वर्युः। यजुर्वेदस्य एकं नाम अस्ति अध्वर्युवेदः। अध्वर्युः प्रधानः यज्ञे, यजुर्वेदः यागप्रधानः, यागे तु प्रधानः प्रक्रियादृष्ट्या अध्वर्युः। ऋग्वेद भाष्यभूमिकायां सायणाचार्यैः लिखितं। सायणाचार्याः यजुर्वेदभाष्यं पूर्वं विरचितवन्तः, ऋग्वेदभाष्यं परं विरचितवन्तः। परम्परायां किम् अस्ति? ऋग्वेदः प्रथमः वेदः, ऋक् यजुः सामः इति अनुपूर्वम्। तथापि यजुर्वेदभाष्यं पूर्वं किमर्थम् इति चेत्, यजुर्वेदः यज्ञप्रधानः प्रक्रियाप्रधानः। तत् प्रक्रियायाः उपकारकत्वेन ऋचः सामानि च भवन्ति। तस्मात् प्रधानः यजुर्वेदः। तस्मात् यज्ञप्रक्रियादृष्ट्या ऋग्वेदः प्रधानो न भवति, यजुर्वेदः एव प्रधानः प्रक्रियादृष्ट्या। प्रसिद्धिः आनुपूर्वी, नामश्रवणेन आनुपूर्वी तु ऋग्वेदः आदिमः इति दृश्यते। पाश्चात्यानां दृष्टिः किमस्ति? ऋग्वेदः आदिमः, यजुर्वेदः ततः परमस्ति, प्रथमः वेदः ऋग्वेदः इत्यादिकम् उच्यते। भाषालोचकापि एवमेव चिन्तयति, भाषाशास्त्रज्ञाः। ऋग्वेदः प्रथमसाहित्यं भवति जगति, ततः परं यजुर्वेदः, सामवेदः। सामवेदविदादपि प्राचीनतमः अस्ति ऋग्वेदः। एवं किमपि कथयन्ति। अस्माकम् एवं नासीत्। पूर्वकाले किमासीत्? सर्वे वेदाः एकरूपाः,
तत्र केचन मन्त्राः ऋग्वेदाः, केचन मन्त्राः सामवेदीयाः, केचन मन्त्राः यजुर्वेदीयाः, एवं मिश्रिता एव आसन्। तद् मन्त्रग्रहणेन एव अयं वेदः, अयमस्ति मन्त्रः इति जनाः गृह्णन्ति स्म इत्युच्यते। किन्तु गच्छता कालेन बुद्धिशक्तेः क्षयात् तथा ग्रहणसामर्थ्यं नष्टम्। तदा किं जातं? वेदे न यागे मन्त्राणाम् उच्चारः कर्तव्यः खलु। तर्हि यत्र ऋन्मन्त्रः वक्तव्यः तत्र साम वक्तुं न शक्यम्। ऋन्मन्त्रः का साममन्त्रः का इत्येव न ज्ञायते इत्यवस्था आगता। तदवस्थायां व्यासमहर्षिभिः किं कृतं? विभजनं कृतम्। एताः ऋचः यजोंषि सामान् डिवाइड कृतम्। पूर्वं पृथक् पृथक् नासीत्। वेदाः सर्वे समानकालिकाः। तत्र अयं पूर्वकालिका परकालिका इति नास्ति। किन्तु भाषाचिन्तकाः ऋग्वेदः प्राचीनः इति कथयन्ति। एतत् वैदिकमतानुसारं न सिद्ध्यति। तस्मात् तेषां नाम किं जागतं? व्यासमहर्षेः नाम वेदव्यासः। व्यस्तवान् खलु, वेदान् व्यस्तवान् वेदव्यासः।